Let's begin the session. Um, we'll hold the spine straight and we just chant 3 ohms so that the mind is gathered over here. Om. So first you chant all five, 1 to 5, and then I'll pick from between and ask you to chant. Okay, let's start. You can unmute yourself. ॐ श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। सञ्जय उवाच तन्तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यम् Idam vada is not a Mahaprana. Vishidantamidam vakyam. विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकश्मलमिदम् विषमे समुपस्थितम् अनायजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यं मास्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रं हृदयदौर्बल्यम् त्यक्त्वोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहौ सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन। Guruna. गुरो गुरो न हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके हत्वा तु कामांस्तु गुरूनिहैव Hatvartha. Hatvartha. हत्वार्थकामांस्तु Vartha tha Mahaprana. हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् Vitva. Rudhira pradigdhan. रुधिरप्रदिग्धान् Good. So now let's start. Vishame. विषमे Hmm. विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन Continue. Keep the flow. क्लैब्यं मास्मगमः पार्थ नैतत्त्वय्युपपद्यते Pratiyotsyaami. प्रतियोत्स्यामि पूजार्हावरिसूदन। Very good. Hmm. गुरो न हत्वा हि महानुभावान् Ashrupurna. अश्रुपूर्णाकुलेक्षणम् Carry on. Carry on. Sorry, in between my this I think so net is not okay. I think Ashrupurna.
अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदौ वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकश्मलमिदम् विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् हृदय अकीर्तिक हृदय दौर्बल्यम्। क्षुद्रौ हृदयदौर्बल्यम् त्यक्त्वोत्तिष्ठ परन्तप One half the is there. Tyaktvottishta. त्यक्त्वोत्तिष्ठ त्यक्त्वोत्तिष्ठ परन्तप Hmm. Continue. क्लैब्यं मास्मग Arjuna Vacha. अर्जुन उवाच कथं भीष्ममहौ सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्याम् Danta. विषीदन्तमिदौ वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकश्मलमिदम् विषमे समुपस्थितम् अनार्यजु Bhunjiya Bhogan. भुञ्जीय भोगान् रुधिरप्रदिग्धान् Shreyo Bhoktum. श्रेयो भोक्तुम् भैक्षमपीह लोके हत्वा तु का हत्वा त हत्वा त Atvartha. Mahaprana. हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् Naitattvai. नैतत्त्वय्युपपद्यते क्षुद्रौ हृदयदौर्बल्यम् Dhaur. Dau. Alpa prana. दौर्बल्यम् त्यक्त्वोत्तिष्ठ परन्तप Kirti. अख्यतिकरमर्जुन Laikyam. क्लैब्यं मास्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रौ हृदयदौर्बल्यम् Not dhau. Dau. Daurbalyam. दौर्बल्यम् त्यक्त्वोत्तिष्ठ परन्तप Continue. अर्जुन उवाच कथं भीष्ममहौ सङ्ख्ये द्रोणं च Ashmalamidam. कष्मलमिदम् विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यं Very good. मास्मगमः Well done. पार्थ Well done. So now I'm going to do same thing for Sanya. You don't go. You can also, like how Sanya was trying to catch up, so you can practice now and again. So with your muted mic, you will say, Hari Om Sanya, back from school, had your lunch and all. Yeah. Okay, Hari Om. Let us start for you. You have memorized 1 to 5, right? Yeah. Okay. You can start. ॐ श्रीपरमात्मने नमः अथ द्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जयोवाच तं तथा कृपयाविष्टम् Katham Bhishma कथं भीष्ममहो सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन गुरु Shrupurna अश्रुपूर्णाकुलेक्षणं व्यशीदन्तमिदौ वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच
कुतस्त्वा कश्मलमिदं Pratiyotsyami. प्रतियोत्स्यामि पूजार्हावरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् Akirti. अकीर्तिकरमर्जुन क्लैप्यमास्मगमः पार्थ नैतत्त्वे युपपद्यते Jarha. पूजार्हावरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके Tvottishtha. त्यक्त्वोत्तिष्ठ परन्तप अर्जुन उवाच कथं भीष्ममहो सङ्ख्ये द्रोणं च मधुसूदन इषुभिः Kashmalamidam. कश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैप्य Excellent. Perfect. Perfect. Pronunciations also and memory is also good. 6 to 10 have you done? Yeah. Okay, so that is the portion for tomorrow. Kriyansh, tomorrow how many you can memorize and come? You can unmute. Maybe 6 to 8. Okay, 6 you have already done. So 7 and 8 only two you can memorize in within tomorrow. Okay, fine. But we need to complete. Then for you, we will do 6 to 8 also. And then day after tomorrow, 9 and 10, we should be able to add. 9 and 10 are smaller verses. Okay. Ma'am, Hmm? there's someone at the door. Can I go get it? Yes, please go ahead. Okay. So now, this week whole week we have kept it for 1 to 10. Okay. So 1 to 5, you are good. Some small alpa prana and this is happening, but we will change that. In the practice, it will come. So tomorrow we will do for you 6, 7, 8, and for Sanya we will do 6 to 10 for tomorrow. Okay. This whole week we are concentrating on that, and depending upon how you would memorize, then the next week we can plan. Okay. 19th is the competition. So the faster you would memorize, more time we will get to practice the whole thing. Let us chant the 3 Oms and end today's session. Oh. See you all tomorrow. Hari Om. Hariom Hariom. Hari Om. Hari Om. Thank Bharat. you.